देव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते सप्तम स्कंधे अथ त्रयोदशो अध्यायः। श्रीराधे। श्रीनारद उवाच। कल्पस्त्वेवं परिव्रज्य देहमात्रावशेषितः ग्रामैकरात्रविधिना निरपेक्षश्चरेन्महीं बिभ्रयादयद्यशौ वासः कोऽपि नाच्छादनं परं त्यक्तं न दण्डलिङ्गादेरन्यत् किञ्चिद् नापदि एक एव चरेद् भिक्षुरात्मा रामो न पाश्रयः सर्वभूतसुहृच्छान्तो नारायणपरायणः पश्येदात्मन्यदो विश्वं परे सदशतो व्यये आत्मानं च परं ब्रह्म सर्वत्र सदसन्मये सुप्तप्रबोधयोः सन्धाव आत्मनो गतिमात्मदृक् पश्यन् बन्धं च मोक्षं च मायामात्रं न वस्तुतः नाभिनन्देद ध्रुवं मृत्युरम् अध्रुवं वास्य जीवितं कालं परं प्रतीक्षेत भूतानां प्रभवाप्ययम् नाशाच्छास्त्रेषु सज्जेत नोपजीवेत जीविकां वादवादांस्त्यजेत तर्कान् पक्षं कञ्चन संश्रयेत् न शिष्यानुबध्नीत ग्रन्थान्नैवाभ्यसेत् बहून् न व्याख्यायमुपयुञ्जीत नारम्भानारभेत् क्वचित् नयतेराश्रमः प्रायो धर्महेतुर्महात्मनः शान्तस्य समचित्तस्य बिभ्रयादुत्वा त्यजेत् अव्यक्तलिङ्गो व्यक्तार्थो मनीष्युन्मत्तबालवत् कविर्मूकवदात्मानं सदृष्ट्या दर्शयन्नृणाम् अत्राप्युदाहरन्तीमम् इतिहासं पुरातनं प्रहरादस्य च संवादं मुनेराजगरस्य च तं शयानं धरोपस्थे कावेर्यां सह्यशानुनि रजस्वलैस्तनूदेशैर्निगूढामलतेजसं ददर्श लोकान् विचरन् लोकतत्त्वविवित्सया व्रतोत्मात्यैः कतिपयैः प्रहरादो भगवत्प्रियः कर्मणा कृतिभिर्वाचा लिङ्गैर्वर्णाश्रमादिभिः न विदन्ति जनायं वै सोऽशाविति न वेति च तं नत्वाभ्यर्च्य विधिवत् पादयोः शिरसा स्पृशन् विवित्सुहृदं प्राचीन्महाभागवतोऽसुरः बिभर्षिकायं पीवानं सोद्यमो भोगवान् यथा वित्तं चैवोद्यमवतां भोगो वित्तवतामिह भोगिनां खलु देहोऽयं पीवा भवति नान्यथा न ते शयानस्य निरुद्यमस्य ब्रह्मन्नुहार्थो यत एव न ते शयानस्य निरुद्यमस्य ब्रह्मन्नुह्यार्थो यत एव भोगः अभोगिनोऽयं तव विप्रदेहः पीवायतस्तद्वदन क्षमं चेत् कविः कल्पो निपुणदृक् चित्रप्रियकथाः समः लोकस्य कुर्वतः कर्म शेषे तद्वीक्षितापि वा। श्रीनारद उवाच। स इत्थं दैत्यपतिना परिपृष्टो महामुनिः स्मयमानस्तमभ्याह तद्वाग्मृतयन्त्रितः। श्री ब्राह्मण उवाच।
वेदेदं सुरश्रेष्ठ भवानन्वार्यसम्मतः इहो परमयोर्नृणां पदान्यध्यात्मचक्षुषा यस्य नारायणो देवो भगवान् हृद्गतः सदा भक्त्या केवलया ज्ञानं धुनोति ध्वान्तम् अर्कवत्। अथापि ब्रूमहे प्रश्नास्तौ राजन्यथा श्रुतं सम्भावनीयो हि भवान् आत्मनः शुद्धिमिच्छताम्। तृष्णया भववाहिन्या योग्यैः कामैर्पूरया कर्माणि कार्यमाणोऽहं नानायोनिषु योजितः। यदृच्छया लोकमिमं प्रापितः कर्मभिर्भ्रमन् स्वर्गापवर्गयोर्द्वारं तिरश्चां पुनरस्य च अत्रापि दम्पतीनाम च सुखायान्याप अनुत्तये कर्माणि कुर्वतां दृष्ट्वा निर्वतोऽस्मि विपर्ययं सुखमस्यात्मनो रूपं सर्वेहो परस्तिस्तनुः मनः संस्पर्शजान् दृष्ट्वा भोगान् वप्स्यामि संविशन् इत्येतदात्मनः स्वार्थं सन्तं विस्मृत्य वै पुमान् विचित्रां सति द्वैते घोरामाप्नोति संसृतिं जलं तदुद्भवैश्छन्नं हित्वाज्ञो जलकाम्यया मृगतृष्णामुपाधावेद् यथान्यत्रार्थदृक्स्वतः देहादिभिर्देवतन्त्रैर् आत्मनः सुखमीहतः दुःखात्ययं चानीशस्य क्रियामोघाः कृताः आध्यात्मिकादिभिर्दुःखैर्विमुक्तस्य कर्हिचित् मर्तस्य कृच्छोपनतैरर्थैः कामैः क्रियेत किं पश्यामि धनिनां क्लेशं लुब्धानां जितात्मनां भयादलब्धनिद्राणां सर्वतोभिविशङ्किनां राजतश्चोरतः शत्रोः स्वजनात् पशुपक्षितः अर्थेभ्यः कालतः स्वस्मान् नित्यं प्राणार्थवद्भयं शोकमोहभयक्रोध रागक्लैव्यश्रमादयः यन्मूलाः शून्यृणां जह्यात् स्पृहां प्राणार्थयोर्बुधः मधुकारमहासर्पौ लोकेऽस्मिन्नो गुरुत्तमौ वैराग्यं परितोषं च प्राप्ता यच्चिच्छया वयं विरागः सर्वकामेभ्यः शिक्षितो मे मधुव्रतात् कृच्छ्राप्तं मधुविदवित्तं हत्वाप्यन्यो हरेत्पतिम् अनीहः परितुष्टात्मा यद्रक्षोपनतादहं नो चेच्छये ब्रह्म आह्वानि महाहिरिवसत्त्ववान् क्वचिदल्पं क्वचिद् भूरि भुञ्जीर्णं स्वादवस्वादु वा क्वचिद् भूरि गुणोपेतं गुणहीनमुत्क्वचित् श्रद्धयोपाहृतं क्वापि कदाचिन्मानवर्जितं भुञ्जे भुक्त्वा तु कस्मिंश्चिद् दिवानक्तं यदृच्छया क्षौमं दुकूलं जिनं चीरं वल्कलमेव वा वसेन्यदपि सम्प्राप्तं दिष्टभुक्तुष्टधीरहं क्वचिच्छयेधरोपस्थे तृणपर्णाश्मभस्मसु क्वचित् प्रासादपर्यङ्के कसिपौ वा परेच्छया क्वचिद् स्नातोऽनुलिप्ताङ्गः सुवासाः संव्यलङ्कृतः
रथे भाश्वैचरे क्वापि दिग्वासाग्रहवद्विभो नाहं निन्दे न च स्तौमि स्वभावविषमं जनम् एतेषां श्रेय आशासे उतैकात्म्यं महात्मनि विकल्पं जुहुयाच्चित्तौ तां मनस्यर्थविभ्रमे मनोवैकारिके हुत्वा तन्मायायां जुहोत्यनु आत्मानुभूतौ तां मायां जुहुयात् सत्यदृङ्मुनिः ततो निरीहो विरमेत् स्वानुभूत्यात्मनि स्थितः स्वात्मव्रतं मयेत्थं ते सुगुप्तमपि वर्णितं व्यपेतं लोकशास्त्राभ्यां भवान् हि भगवत्परः। श्री नारद उवाच धर्मं पारमहंस्यं वै मुनेः श्रुत्वा सुरेश्वरः पूजयित्वा ततः प्रीत आमन्त्र्य प्रययो गृहम् इति श्रीमद्भागवते पारमहंस्यां संहितायां सप्तम स्कन्धे युधिष्ठिर नारद संवादे यति धर्मे त्रयोदशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ चतुर्दशो अध्यायः। श्री युधिष्ठिरुवाच गृहस्थ एतां पदवीं विधिना येन चाञ्जसा याति देवर्षे ब्रूहि मादृशो ग्रहमूढधीः। श्री नारद उवाच गृहेष्वस्थितो राजन् क्रियाः कुर्वन् ग्रहोचिताः वासुदेवार्पणं साक्षात् उपासीत महामुनीन् शृण्वन् भगवतो भीक्ष्णम् अवतार कथामृतं श्रद्धानो यथा कालम् उपशान्त जनावृतः सत्सङ्गाच्छनकैः सङ्गम् आत्मजायात्मजादिषु विमुञ्चेन मुच्यमानेषु स्वयं स्वप्नवदुत्थितः यावदर्थमुपासीनो देहे गेहे च पंडितः विरक्तो रक्तवत् तत्र नृलोके नरतं न्यसेत् ज्ञातयः पितरौ पुत्रा भ्रातरः सुहृदो परे यद्वदन्ति यदिच्छन्ति चानुमोदेत निर्ममः दिव्यं भौमं चान्तरिक्षं नित्यमच्युत निर्मितं तत्सर्वम् उपभुञ्जान एतत् कुर्यात् स्वतो बुधः यावद् ह्रियेत जठरं तावत् स्वत्वं हि देहिनाम् अधिकं यो विमन्येत स स्तेनो दण्डमर्हति मृगोष्ठखरमर्काखो सरीसृप खगमक्षिकाः आत्मनः पुत्रवत् पश्येत् तैरेषामन्तरं कियत् त्रिवर्गं नातिकृच्छ्रेण भजेत गृहमेध्यपि यथा देशं यथा कालं यावद्दैवोपपादितम् आश्वाघान्तेव सायेभ्यः कामान् संविभजेद यथा अप्येकामात्मनोदारां नृणां स्वत्वग्रहो यतः जहेयाद यदर्थे स्वप्राणान् हन्याद वा पितरं गुरुं तस्यां स्वत्वं स्त्रियां जहेयाद यस्तेन याजितो जितः क्रमिबिड्भस्मनिष्ठान्तं क्वेदं तुच्छं कलेवरं क्व तदीयरतिर्भार्या क्वायमात्मा नभश्छदिः सिद्धैर्यज्ञाविशिष्टार्थैः कल्पयेद व्रतिमात्मनः शेषे स्वत्वं त्यजन् प्राज्ञः पदवीं महतामियात् देवानृषीन् नरभूतानि पितॄनात्मानमन्वहं स्ववृत्त्यागतवित्तेन यजेत पुरुषं पृथक् यर्हात्मनोऽधिकाराद्याः सर्वाः स्युर्यज्ञसम्पदाः वैतानिकेन विधिना
अग्निहोत्रादिना यजेत् न ह्यग्निमुखतोऽयं वै भगवान् सर्वयज्ञभुक् युज्येत हविषा राजन् यथा विप्रमुखे हुतैः तस्माद् ब्राह्मणदेवेषु मर्त्यादिषु यथार्हतः तैस्तैः कामैर्यजस्वैनं क्षेत्रज्ञं ब्राह्मणा ननु कुर्यादापरपक्षीयं मासि पृष्ठपदे द्विजः श्राद्धं पित्रोर्यथावित्तं तद्बन्धूनां च वित्तवान् अयने विषुवे कुर्याद् व्यतिपाते दिनक्षये चन्द्रादित्योपरागे च द्वादशी श्रवणेषु च तृतीयायां शुक्लपक्षे नवम्यामथ कार्तिके चतस्रस्वप्यष्टकासु हेमन्ते शिशिरे तथा माघे चासितसप्तम्यां मघाराकाशमागमे राकया चानुमत्या वा मासर्क्षाणि युतान्यपि द्वादश्यामनुराधा स्यात् श्रवणस्तिस्र उत्तराः त्रिष्वेशेकादशी वासु जन्मर्क्ष श्रोणयोगयुक् त एते श्रेयसः काला नृणां श्रेयो विवर्धनाः कुर्यात् सर्वात्मनैतेषु श्रेयो मोघं तदायुषः एषु स्नानं जपो होमो व्रतं देवद्विजार्चनं पितृदेवनृभूतेभ्यो यद्दत्तं तद्ध्यनश्वरं संस्कारकालो जायाया अपत्यस्यात्मनस्तथा प्रेतसंस्थामृताश्च कर्मण्यभ्युदये नृप अथ देशान् प्रवक्ष्यामि धर्मादिश्रेय आवहान् स वै पुण्यतमो देशः सत्पात्रं यत्र लभ्यते बिम्बं भगवतो यत्र सर्वमेतच्चराचरं यत्र हा ब्राह्मणकुलं तपोविद्यादयान्वितं यत्र यत्र हरेरर्चा सदेशः श्रेयसां पदम् यत्र गङ्गादयो नद्यः पुराणेषु च विश्रुताः सरांसि पुष्करादीनि क्षेत्राण्यर्हाश्रितान्युत कुरुक्षेत्रं गयशिरः प्रयागः पुलहाश्रमः नैमिषं फाल्गुनं सेतुः प्रभासोऽथ कुशस्थले वाराणसी मधुपुरी पम्पाविन्दुसरस्तथा नारायणाश्रमो नन्दा सीतारामाश्रमादयः सर्वे कुलाचला राजन् महेन्द्रमलयादयः एते पुण्यतमा देशा हरिरर्चाश्रिताश्च ये तान् देशान् निसेवेत श्रेयस्कामो ह्यभीक्ष्णसः धर्मो ह्यत्रेहितः पुंसां सहस्रादिफलोदयः पात्रं त्वेत्र निरुक्तं वै कविभिः पात्रवित्तमैः हरिरेवैक उर्वीश यन्मयं वै चराचरं देवर्षिहत्सु वै सत्सु तत्र ब्रह्मात्मजादिषु राजन्यदग्रपूजायां मतः पात्रतयाच्युतः जीवराशिभिराकीर्ण आण्डको सङ्घ्रिपो महान् तन्मूलत्वादच्युतेज्या सर्वजितात्मतर्पणं पुराण्यनेन स्रष्टानि नृतिर्यग्रशिदेवताः शेते जीवेन रूपेण पुरेषु पुरुषो ह्यसौ ते स्वेषु भगवान् राजन् स्तारतम्येन वर्तते तस्मात् पात्रं हि पुरुषो यावानात्मा यथेयते दृष्ट्वा तेषां मिथो नृणाम् अवज्ञानात्मतां नृप
त्रेतादिषु हरेरर्चा क्रियायै कविभिः कृता। ततो अर्चायां हरिं केचित् संश्रद्धाय सपरेयया उपासत उपास्तापि नार्थदा पुरुषद्विषाम् उपासत उपास्तापि नार्थदा पुरुषद्विषाम्। पुरुषेष्वपि राजेन्द्र सुपात्रं ब्राह्मणं विदुः तपसा विद्यया तुष्ट्या धत्ते वेदं हरेस्तनुं। नन्वस्य ब्राह्मणा राजन् कृष्णस्य जगदात्मनः पुनन्तः पादरजसा त्रिलोकीं देवतं महत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे सदाचार निर्णयो नाम 14 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।